भारतवर्षस्य दक्षिणस्यां दिशि विभासमानः विभाण्डकमुनि तदात्मजा ऋष्यशृङ्ग तपःप्रभाव परिभूषितः तुङ्गातरङ्गसमालिङ्गितः शृङ्गगिरिनामायं पुरविशेषो विराजते। सनातनधर्मस्य पुनरुद्धारविधातारः श्रीशङ्करभगवत्पादाः मण्डूकभुजङ्गयोः स्वभाववैरिणोः सङ्गविशेषम् आलक्ष्य शारदाम्भोजवदनां शारदां दक्षिणाम्नाय पीठञ्च इह प्रत्यतिष्ठिपन् षट्त्रिंशत्तमानां पीठाधीश्वराणां जगद्गुरूणां श्रीभारतीतीर्थमहास्वामिनाम् आशिषः सम्प्राप्य शृङ्गेरीनगरस्य अनतिदूरे मेणसे इत्याख्ये प्रदेशे देशस्य प्रधानमन्त्रिचरः श्रीराजीवगान्धीमहोदयः इमं परिसरं समारभत। दश एकरे परिमिते विशाले प्रदेशे संस्थापितस्यास्य परिसरस्य मुख्यं भवनं भारती इति नामांकितं, यत्र प्राशासनिकं शैक्षिकञ्च कार्यं प्रवर्तते। भवनस्य दक्षिणपार्श्वे मीमांसाविद्याशाखा, वेदवेदाङ्गवेदभाष्यविद्याशाखा, नव्यन्यायविद्याशाखा, श्रीशारदाबालिकाच्छात्रावासः इत्येतानि स्थानानि विद्यन्ते। वामपार्श्वे श्रीऋष्यशृङ्गबालकच्छात्रावासः निर्मितः। मुख्यभवनस्य पृष्ठतः अतिथिगृहं क्रीडाङ्गणञ्च वर्तेते। यदा पूर्वप्रधानी अस्मान् द्रष्टुं शृङ्गगिरिं समायासीत् तदा तत्सन्निधौ विषयोऽयम् अस्माभिः प्रास्तूयत। स च महत्या श्रद्धया अस्माकं मनसि वर्तमानमिमं सङ्कल्पं नितराम् अन्वमोदिष्ट यथा वा अयं सङ्कल्पः फलेग्रहिर्भूयात् तथा यतिष्ये इति प्रतिज्ञासीत्। अस्य च विद्यापीठस्य स्थापनम् अभूत्। इदमेव अस्माकं मनसः नितरां प्रमोदं जनयति। जगद्गुरूणां श्री श्री भारतीतीर्थमहास्वामिनां सङ्कल्पमनु भूतपूर्वप्रधानमन्त्रिणः श्रीमतः राजीवगान्धीमहोदयस्य उपक्रमेण द्विनवत्युत्तर एकोनविंशतितमे वर्षे राजीवगान्धी नाम अयं परिसरः प्रादुरभूत्। सप्तदशोत्तर एकोनविंशतितमे वर्षे तदानीन्तनराज्यपालानां जगद्गुरूणाञ्च समक्षं पूर्वच्छात्राणां नानाप्रदेशसमामन्त्रितानां विद्वत्तल्लजानाम् उपस्थितौ रजतमहोत्सवः सुसम्पन्नः। अस्य पञ्चविंशतिवर्षाणि व्यत्यगुः षड्विंशे वर्षे विद्यापीठमिदं पदं निदधाति। इत्थमेव अस्य विद्यापीठस्य इतः पञ्चविंशतिवर्षोत्तरं स्वर्णोत्सवो भविष्यति, तथैव शतवर्षोत्तरं शतमानोत्सवोऽपि भविष्यति। केन्द्रीयसंस्कृतविश्वविद्यालये परिसरेषु अस्मिन्नेव परिसरे मीमांसाविद्याशाखा वर्तते। योमहोत्सवेषु अस्माकं राजीवगान्धीपरिसरः नवकृत्वः प्रथमस्थानेन विजयवैजयन्तीं प्राप्नोत्। राष्ट्रियशिक्षानीतेः अनुसारं पाठ्यक्रमः तत्र तावत् शास्त्रीस्तरे वर्षत्रयात्मकः पाठ्यक्रमः, शास्त्रीप्रतिष्ठास्तरे वर्षचतुष्टयात्मकः पाठ्यक्रमः, आचार्यस्तरे एकवर्षात्मकः वर्षद्वयात्मकश्च पाठ्यक्रमः,
शिक्षाशास्त्रिस्तरे वर्षद्वयात्मकः पाठ्यक्रमः च निर्धारितो वर्तते। शास्त्रिस्तरस्य शास्त्री प्रतिष्ठास्तरस्य च पाठ्यक्रमे स्वशास्त्रीयविषयः, स्वशास्त्रसम्बद्धविषयः, स्वशास्त्रेतरविषयः, भाषादक्षता, सङ्गणकविज्ञानं, नैतिकमूल्याधारितशिक्षा, कौशलाधारितशिक्षा, पर्यावरणविज्ञानं, पाण्डुलिपिसम्पादनं, प्रशिक्षुतासेवा च अन्तर्भवति। एवमेव आचार्यस्तरस्य पाठ्यक्रमे स्वशास्त्रीयविषयः, आधुनिकपरम्परागतविषयः, पाठ्येतरगतिविधयः, शोधपरकविषयः, प्रशिक्षुतासेवा च अन्तर्भवति। व्याकरण, न्याय, मीमांसा, वेदांत, ज्योतिष, साहित्य, वेदभाष्याख्यासु विद्याशाखासु शास्त्री आचार्य विद्यावारिधि इत्युपाधिं प्राप्तुं अवसराः वर्तन्ते। कक्षासु अधीतानां विषयाणां अवगतिः छात्रैः प्रयोगद्वारा सम्पाद्यते। तदर्थं प्रयोगशालाः वर्तन्ते। तत्र मनोविज्ञानप्रयोगशाला, प्रौद्योगिकीप्रयोगशाला, भाषाप्रयोगशालाः विद्यन्ते। तत्र मनोविज्ञानप्रयोगशालायां दर्पणरेखाङ्कनम्, अवधानविस्तारः, प्रासङ्गिक अन्तर्बोधपरीक्षा, रोषामशिपरीक्षा इत्यादिपरीक्षां कर्तुं साधनानि वर्तन्ते। भाषाविकासार्थं भाषाप्रयोगशालायां गणकयन्त्राणि, श्रव्यसाधनानि च साहाय्यम् आचरन्ति। प्रौद्योगिकप्रयोगशालायां स्लैड् प्रोजेक्टर्, ओवर्हेड् प्रोजेक्टर् इत्यादि उपकरणैः शिक्षणाधिगमप्रक्रिया सरलं सुलभञ्च क्रियते। ज्योतिषेऽपि प्रयोगानां प्राचुर्यं दृश्यते। अयनसाधनं, दिक्साधनम्, अक्षांशसाधनम् इत्यादीनां पाठनं प्रयोगद्वारा एव भवति। विद्यापीठस्य हृदयं ग्रन्थालयः। सर्वशास्त्रग्रन्थैः, विविधविशिष्टपत्रिकादिभिश्च सुशोभते। छात्राणाम् अध्ययनार्थं सुष्ठुव्यवस्था कल्पिता वर्तते। तदर्थं वाचनालयः, सङ्गणकयन्त्राणि, वैफै व्यवस्था च प्रदत्ता। केन्द्रीयग्रन्थालयः, विभागीयग्रन्थालयश्च पृथक् छात्रोपकारकः भवति। केन्द्रीयग्रन्थालये एकविंशतिसहस्राधिकपुस्तकानि, द्वाविंशतिः सहस्राधिकग्रन्थभागाः, 20,000 पाठ्यपुस्तकानि, 1,200 आधारग्रन्थाः, 28,000 पाण्डुलिपिग्रन्थाश्च विद्यन्ते। तेन सह नानाभाषासम्बद्धाः पत्रिकाः, प्रश्नपत्रकोशः, शोधपत्रिकाः, भाण्डशालाश्च छात्राणां ज्ञानवृद्ध्यर्थम् उपकुर्वन्ति। अस्मिन् वर्षे 50,300 छात्राः परिसरे प्रविष्टाः, अध्यापकाः 45 सन्ति। छात्राणाम् अध्यापकानां च रेश्यो 7 अस्ति। वेल्यू एडेड् कोर्सस् मध्ये 90 छात्राः प्रविष्टाः। अस्मिन् वर्षे मुक्तस्वाध्यायपीठस्य शैक्षिकविकासकेन्द्रम् आरब्धमस्ति। तत्र 17 अध्यापकाः नियुक्ताः। न्याये, वेदान्ते, व्याकरणे, मीमांसायाञ्च निष्णाताः विपश्चितः अत्र न्ययुज्यन्त। यादृशान् विदुषः अन्यत्र विद्यापीठेषु द्रष्टुं वयं न पारयामः, तादृशा विद्वांसः अत्र अध्यापननिरता इत्यपि भगवत्याः शारदायाः कृपाविशेष इत्येव वयं मन्यामहे। शारदाम्बायाः उभयेषां जगद्गुरूणाञ्च इच्छाशक्त्या, अत्रत्यानां सर्वेषामपि आचार्याणां ज्ञानशक्त्या, अत्रत्यच्छात्राणां क्रियाशक्त्या च निरन्तरम् एधमाने अस्मिन् परिसरे एव अहमपि अधीत्य अधुना अत्रैव सहायकाचार्यरूपेण कार्यं कुर्वन् वर्ते। जगद्गुरुभिरेव स्वर्णाङ्गुलीयकैः सम्मानिताः अनेके विद्वांसः अत्र विद्यन्ते, ये च नान्यत्र उपलभ्यन्ते। अत्याः सर्वेपि आचार्याः परस्परं सौहार्देन कार्यं कुर्वन्ति, छात्रेभ्यः अत्यन्तं स्नेहेन पाठयन्ति। 23 राज्येभ्यः
छात्राः अत्र अधीयानाः वर्तन्ते इत्येतदेव अस्य परिसरस्य वैशिष्ट्यं द्योतयति। अत्र अधीयानाः छात्रा अपि महता उत्साहेन महत्या श्रद्धया अधीयते। तदप्यस्माभिः साक्षात्कृतम्। अस्माकं विश्वविद्यालये उत्तमसमयसारिणी तदनुसृत्य एव कक्षाः अपि प्रचलन्ति, उत्तमग्रन्थालयः अपि वर्तते, एवं छात्रावासे सर्वेषां कृते भोजनव्यवस्था, सर्वेषां कृते छात्रवृत्तिः, एवं रीत्या सर्वेषु अपि विषयेषु नितरां विशिष्टः एव वर्तते अस्माकं राजीवगान्धीपरिसरः। डाक्टर् चन्द्रशेखरभट्टवर्याणां मार्गदर्शने शोधकार्यं कुर्वती अस्मि। अत्र शोधच्छात्राणां कृते सङ्गणकानां व्यवस्था, ग्रन्थालयस्य व्यवस्था, फ्री वैफै व्यवस्था च वर्तते। एवं शोधच्छात्राणां कृते प्रतिमासम् 8,000 शोधच्छात्रवृत्तिः अपि प्रदीयते। सार्धनववादनतः अस्माकं शोधकार्यम् अत्र प्रचलति। सायं 5 वयम् अस्माकं कार्यं कुर्वन्तः भवामः। परिसरः अयं शोधकार्यार्थं बहु उत्तमः वर्तते। 53 छात्राः विगत 5 विद्यावारिधि उपाधिम् अवाप्नुवन्। सम्प्रति 24 छात्राः अनुसन्धानं कुर्वन्तः वर्तन्ते। सम्प्रति अहं पुरीस्थे श्रीजगन्नाथसंस्कृतविश्वविद्यालये व्याकरणविभागे सहाचार्यपदवीम् आरूढवान् अस्मि। दृष्ट्या सम्प्रति अस्य विभागस्यापि अध्यक्षपदम् अहम् आरूढवान् अस्मि। अस्यैव परिसरस्य वैशिष्ट्यं यद् शृङ्गेरिपरिसरात् अयम् अधीतवान्। शृङ्गेरिपरिसरे परिसरस्य अयं छात्रः इत्युक्तौ तथा मानं भवति। 2007 वर्षे यदा अहं तिरुपतिविद्यापीठात् शास्त्रीकक्षां समुत्तीर्य आचार्यकक्षाम् अध्येतुं शृङ्गेर्यां श्रीराजीवगान्धीपरिसरं प्रति अगमं, तदा तत्र छात्राणां अध्यापकानां च मिथः संस्कृतेनैव व्यवहारं दृष्ट्वा अत्यन्तं प्रमुदितान्तःकरणः अभूवम्। सत्यम् इदम् अहं ब्रवीमि, यद्यहं श्रीराजीवगान्धीपरिसरं प्रति अध्ययनाय न अगमिष्यम्, तर्हि यत्र अहम् अधुना वर्ते तत्र नाहम् अवर्त्स्यम्। विगतेषु 5 शैक्षणिकवर्षेषु सम्पूर्णकेन्द्रीयविश्वविद्यालयस्तरे वार्षिकपरीक्षासु प्रथमस्थानभाजः छात्राः 20 सन्ति। ऐषमः लण्डन् देशे नेहरूकेन्द्रे, ऐर्लेण्ड् देशे डुब्लिन् नगरे नगरशालायाञ्च, एवं नवदेहल्याञ्च प्रवृत्ते IGNCA 37 स्थापनादिवसोत्सवे भगवदज्जुकीयप्रहसनप्रदर्शने परिसरीयाः छात्राः अभिनीतवन्तः। यत्र च साहित्यविद्याशाखायाः प्राध्यापकः डाक्टर् राघवेन्द्रभट्टः अपि आसीत्। छात्राः संस्कृतलघुचलच्चित्राणां निर्माणं सोत्साहं कुर्वन्ति। तेषु प्रज्वलजोशीनामा छात्रः संस्कृतभारत्या सञ्चालितायां विश्वसंस्कृतचलच्चित्रमहोत्सवे निर्देशनविभागे तृतीयपुरस्कारेण सह 50,000 उत्तमसंहिताविभागे 10,000 सभाजितः, यश्च अस्मिन् चित्राङ्कनेऽपि साह्यं समाचरत्। कौमुदीमहोत्सवे, रूपकमहोत्सवे च चतुः आयोजिते 4 अपि प्राथम्यं प्राप्तम्। 3 परिसरीयच्छात्राः अष्टावधानं देशे बहुत्र कुर्वाणाः सन्ति। तत्र युगलाष्टावधानं सूर्यहेब्बार उमामहेश्वराभ्यां क्रियते। बहवः छात्राः दीक्षितान् जैनसाध्वीसाधून् संस्कृतसम्भाषणं शास्त्राणि च पाठयन्ति। सम्भाषणशिबिराणि छात्राः सर्वत्र चालयन्ति।
राज्य राष्ट्रस्तरीय शास्त्र भाषण शलाका नाटक यौमहोत्सव राष्ट्रीय संस्कृत विद्यापीठीय प्रातिभादि स्पर्धासु आहत्य पंचसु वर्षेषु द्व्यधिकं शतं प्रथमस्थानानि एकोनपञ्चाशत् द्वितीयस्थानानि चत्वारिंशत् तृतीयस्थानानि इति आहत्य पंचसु वर्षेषु एकनवत्युत्तरशतं स्थानानि परिसरेण प्राप्तानि। दक्षिणाम्नाय शृंगेरी शारदापीठ संचालित श्रीमद्भगवद्गीता कंठपाठ परीक्षायां जगद्गुरूणां सन्निधौ जायमानायां परिसरीय छात्रे योगिता डी छत्रे श्रीनिधि एम भट्ट च उदतरताम्। गीता जयंती दिने परिसर छात्रैः भगवद्गीता पारायणम् अनुष्ठीयते। श्रीराम नवमीम् उपलक्ष्य त्रिषु दिनेषु छात्रैः अध्यापकैश्च अखंड रामायण पारायणम् अहोरात्रं यावत् समाप्ति अनुष्ठीयते। प्रतिवर्षं संस्कृत दिवसम् उपलक्ष्य संस्कृतोत्सवः श्रृंगेरी श्रीमठे जगद्गुरूणां सन्निधौ आचर्यते। प्रतिवर्षं वार्षिकोत्सवे जगद्गुरवः परिसरमागत्य अनुग्रहभाषणं आशीर्वचनं प्रदाय अनुगृह्णन्ति। सर्वे अध्यापकाः ICT माध्यमेन पाठयितुं सक्षमाः। वेदांत विद्याशाखायां तंत्रांश निर्माणे छात्रान् प्रोत्साहयन्ति। तंत्रांश निर्माणाय आधुनिक विषयाध्यापकेन संगणक संबंधि प्रशिक्षण दीयते। IKS द्वारा शब्दकल्पद्रुमादि परियोजनायां द्वयोः पर्याययोः आहत्य 26 छात्राः सफलतया परियोजनाः समाप्य एकैकेन छात्रेण 40,000 उपकारवेतनत्वेन 10,000 इतरव्ययत्वेन इत्याहत्य 13,00,000 धनं स्वीकृतम्। सम्प्रत्यपि न्यायविद्याशाखायां 20,00,000 परियोजना IKS द्वारा संप्राप्ता। छात्राः तेनाली शास्त्रपोषित सभा अहमदनगरस्थ दत्तात्रेय देवस्थानम् तिरुमल तिरुपति देवस्थान पुण्यपत्तनस्थ शास्त्रोत्तेजक सभाभिः संचाल्यमानासु परीक्षां ददतः वर्तन्ते। परिसरीय सांस्कृतिक समित्या नाटक प्रशिक्षणं छात्रेभ्यः दीयते। व्याकरण छात्रैः सूचना फलके प्रतिदिनं शब्दान् जानीमहे इति नामना कश्चित् शब्दः परिचायते। अत्र अध्यापकाः विविधाभिः संस्थाभिः सम्मानिताः। स्वच्छ भारताभियाने छात्राः अध्यापकाः कर्मचारिणश्च आत्मानं व्यापारयन्ति। 29/9/2021 दिनांके AAA निरीक्षणं संपन्नम्। नूतन शैक्षिक भवनं निर्माणे वर्तते। एवमेव प्रतिवर्षं वार्षिकोत्सवं उपलक्ष्य नानाविधाः सांस्कृतिकाः शैक्षिकाः क्रीडात्मकाः स्पर्धाः आयोज्यन्ते। परीक्षा पे चर्चा संविधानदिनं राज्योत्सवः स्वातंत्रोत्सवः गणराज्योत्सवः गुरुपूर्णिमा मातृभाषादिनं योगदिनं इत्यादिकमपि छात्राणां विकासाय आयोजिताः। छात्राणां सामाजिकहितचिन्तनबुद्धिजागरणाय रक्तदानशिबिरादिकमपि आयोजितम्। परिसरः छात्राणां सर्वतोमुखविकासार्थं बहुविधकार्यक्रमान् अनुतिष्ठति। एषु कार्यक्रमेषु वाग्वर्धिनीपरिषद्द्वारा प्रतिसप्ताहं गुरुवासरे छात्राणां शास्त्रज्ञानविकासाय प्रश्नोत्तरसहितभाषणकार्यक्रमः आयोज्यते। छात्राः स्वाभीष्टं विषयमाश्रित्य भाषन्ते। अनेन छात्राणां वाक्कौशलविकासेन सह
शास्त्रवाक्यार्थकरणसामर्थ्यस्यापि विवृद्धिः जायते। छात्राणां शास्त्रज्ञानाय अध्यापकानां वाक्यार्थः वाक्यार्थपरिषद्द्वारा क्रियते। पुनश्च राष्ट्रस्तरीयविदुषां विशेषोपन्यासः शारदाविशिष्टव्याख्यानमालाख्य विशिष्टकार्यक्रमेण आयोज्यते। प्राशासनिकक्षेत्रे बयोमेट्रिक् डिजिटल् डिस्प्ले पेनल् वित् केमरा एण्ड् स्पीकर्स् डिजिटल् नोटिस् बोर्ड् कम्प्यूटर् स्केनर् प्रिण्टर् सिसिटिवि वैफै इत्येतानि उपयुज्यन्ते। नेट् स्लेट् एन् टि ए स्पर्धात्मकपरीक्षानिमित्तं विशिष्टप्रशिक्षणं दीयते। नमस्कारः। अस्मिन् राजीवगान्धीपरिसरे मम भ्रातुष्पुत्री सिन्दुरा पठति। मै डाटर् गौरी कमलापुर्कर् इस् स्टडिङ्ग् इन् बि ए सेकेण्ड् इयर् शास्त्री इन् राजीवगान्धी केम्पस्। मम पुत्री अपि आचार्यप्रथमवर्षे व्याकरणशास्त्रं पठति। अस्मिन् परिसरे अध्ययनाध्यापनं सुष्ठु प्रवर्तते, तदर्थम् अपेक्षितानि सर्वविधसौविध्यानि अत्र वर्तन्ते। ऐ एम् वेरि हेपी वित् हर् पर्फार्मेन्स् बिकास् She is now confident in speaking, writing and conversing in Sanskrit. Rajiv Gandhi parisarasya prasiddhihi deshe sarvatra vyaprata iti karanatah mama putri svechhaya tatra adhyayanartham pravishat. Asmin parisare uttamah chhatravasah, chhatravase chhatranam anukula bhojana vyavastha, अनन्तरं प्रयोगशालाः एवं बहुविध क्रियाकलापानाम् आयोजनं सर्वत्र प्रत्येकं छात्रस्य उपरि विशिष्टम् अवधानं यथा मेंटर मेंटी सिस्टम् विशिष्य रेमिडियल क्लासेस् अपि अत्र प्रवर्तन्ते। परिसरेस्मिन् ये छात्राः पठन्ति ते सर्वेपि अखिलभारतीय स्पर्धासु बहुत्र पुरस्कारान् प्राप्य सभाजितास्सन्ति। तेषां या प्रतिभा अस्ति तस्याः पृष्ठतः अध्यापकानां परिश्रमः वर्तते इति निश्चितम्। बालकछात्रावासे एकषष्टिः प्रकोष्ठाः वर्तन्ते, तत्र 24,000 छात्राः वसन्ति। बालिकाछात्रावासे 40 प्रकोष्ठाः सन्ति, 96 बालिकाः वसन्ति। उभयत्र भोजनव्यवस्था कल्पिता वर्तते। एवमेव सिसिटिवि दूरदर्शनं पेयजलं स्नानार्थम् उष्णजलं योगशाला मुक्तव्यायामशाला इत्यादिव्यवस्थाः प्रकल्पिताः, तथा च विद्युतः अभावे जनरेटर् व्यवस्थापि विद्यते। बालिकाछात्रावासे सानिटरी नाप्किन् वेण्डिङ्ग् मशिन् अस्ति। दिव्याङ्गानाम् उपयोगाय विशिष्टा व्यवस्था परिकल्पिता अस्ति। तेषां सौविध्याय व्हील्चेर् ब्रैल्लिप्याम् उपनिबद्धाः ग्रन्थाश्च वर्तन्ते। ब्रैल्लिपिसम्बद्धसङ्गणकव्यवस्था उपक्रान्ता। रूपसम्बन्धस्य साधनात् सिद्धसाधनं समवायसाधने प्रवृत्तस्य अनुमानस्य विद्यमानप्राच्यवस्तुसङ्ग्रहालयद्वारा छात्राः इतिहासविषयकज्ञानं प्राप्नुवन्ति। संस्कृतोत्सवादि कार्यक्रमेषु सामाजिकानां जागरणाय शोभायात्रायाः आयोजनं क्रियते। वीथीनाटकादिभिः सामाजिकजागृतिः संस्कृतेन सम्पाद्यते। परिसरेऽस्मिन् सङ्गोष्ठ्यादीनां कार्यक्रमाणाम् आयोजनार्थं सभागृहं वर्तते। योगाभ्यासार्थं छात्राणां कृते योगकेन्द्रम्, आरोग्यरक्षणार्थं स्वास्थ्यकेन्द्रं, महिलानां कृते विश्रामप्रकोष्ठः वर्तन्ते। सौरशक्तेः उपयोगः छात्रावासे क्रियते, पुनः अवकरकण्डोलाः अपेक्षितस्थलेषु स्थापिताः। ओषधीनां विवृद्ध्यर्थं प्राचुर्येण श्रमः विहितः। प्रतिवर्षं परिसरद्वारा यूजीसी केर्लिस्टेड् पत्रिके शारदा तथा वाक्यार्थभारती च प्रकाश्येते। शिक्षाशास्त्रपक्षतः शिक्षाधारा इति पत्रिका प्रकाश्यते। श्री महागणपतिवाक्यार्थसभायां जगद्गुरूणाम् आध्यक्ष्ये प्रवर्तमानायां देशे सकलप्रदेशाहूतविद्वत्सभायां 85 विद्वत्सु
नवपरिसरीयाः अध्यापकाः प्रतिवर्षं वाक्यार्थं विदधति। तत्रापि अत्रत्य पूर्वच्छात्रः सम्प्रति अध्यापकः डाक्टर् राघवेन्द्र अरोळि अपि वर्तते इति विशेषः। संस्कृतमयवातावरणम् अस्य परिसरस्य महद्वैशिष्ट्यम्। अत्र पठनपाठनञ्च संस्कृतमाध्यमेनैव प्रचलति। न केवलं छात्राः अपि तु कार्यालयीयाः कर्मचराश्च संस्कृतेन व्यवहरन्ति। देशे प्रथितयशस्काः, शास्त्रेषु कृतभूरिपरिश्रमाः, राजीवगान्धीपरिसरमेत्य स्वविद्वत्पूर्णवाक्यार्थादिभिः व्युत्पित्सून् छात्रान् अध्यापकांश्च उदबोधयन्। सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत्। ॐ असतो मा सद्गमय तमसो मा ज्योतिर्गमय मृत्योर्मा अमृतं गमय। ॐ